नमस्ते इवत्तु 2ನೇ ಅಧ್ಯಾಯತ 1 ರಿಂದ 27 ಶ್ಲೋಕಗಳು ಅಥದ್ವಿತೀಯೋದ್ಯಾಯಃ ಸಂಖ್ಯಯೋಗಃ ಸಂಜಯವಾಚ ತಂ ತಥಾ ಕೃಪಯಾ ವಿಷ್ಟಮಶ್ರುಪೂರ್ಣಾ ಕುಲೇಕ್ಷಣಂ ವಿಶೀದಂತಮಿதம் ವಾಕ್ಯಮವಾಚ ಮಧಸೂದನಃ ಶ್ರೀ ಭಗವಾನುವಾಚ कुतस्त्वाकस्मनभिदं विषमे समुपस्थितम् अनार्यजुष्टमस्वर्ग्यमकीर्तिकरमर्जुन क्लैव्यं मास्मगमः पार्थनैतत्त्वय्युपपद्यते क्षुद्रं हृदय दौर्बल्यं त्यक्तोोत्तिष्ठपरन्तप अर्जुन उवाच कथं भीष्ममहं सङ्ख्ये द्रोणं च मधुसूदन इषुभिः प्रतियोत्स्यामि पूजार्हवरिसूदना गुरून हत्वा हि महानुभावान् श्रेयो भोक्तुं हत्वार्थकामास्तु गुरूनिहैव भुञ्जीय भोगान् रुधिरप्रदिधान् न चैतद्विद्मः कतरन्नो गरीयो यदि वा नो यानेव हत्वानजियीविषामस्तेवस्थिताः प्रमुखेधार्तराष्ट्राः कार्पण्यदोषोपहतः स्वभावः पृच्छामि त्वां धर्मसम्मूढचेताः यच्छ्रेयः स्यान्निश्चितं ब्रूहि तन्मे शिष्यस्तेऽहं शाधिमान् त्वां प्रपन्नं न हि प्रपश्यामि ममापनुद्याद्यच्छोकमुच्छोषणमिन्द्रियाणाम् अवाप्यभूमा वसपत्नमृद्धं राज्यं सुराणामपि चाधिपत्यं सञ्जयोवाच एवमुक्त्वा हृषि केशं गुडाकेशः परन्तप इति गोविन्दमुक्त्वा तूष्णीं बभूमः तमुवाच हृषि केशः भारत सेनयोरुभयोर्मध्ये विशीदन्तमिदं वचः श्रीभगवानुवाच अशोच्यानन्वशोचस्त्वं प्रज्ञावादाश्च भाषसे गतासू न गतासूंश्च नानुशोचन्ति पण्डिताः न त्वेवाहं जातुनासं न त्वं ने मे जनाधिपाः न चैव न भविष्यामः सर्वे वयमतः परम् देहिनोऽस्मिन् यथा देहे कौमारं यौवनञ्जरा तथा देहान्तरप्राप्तिर्धीरस्तत्र न मुह्यति मात्रास्पर्शास्तु कौन्तेयशीतोष्णसुखदुःखदाः आगमापायिनो नित्यास्तां सितिक्षस्वभारत यं हि न व्यथयन्त्येते पुरुषं पुरुषर्षभ समदुःखसुखं धीरं सोऽमृतत्वाय कल्पते नासतो विद्यते भावो नाभावो विद्यते सतः उभयोरपि दृष्टोन्तस्वनयोस्तत्त्वदर्शिभिः अविनाशितु तद्विद्धि येन सर्वमिदं ततं विनाशमव्ययस्यास्य न कश्चित् कर्तुमर्हति अन्तवन्तैमे देहानित्यस्योक्तः शरीरिणः अनाशिनो प्रमेयस्य तस्माद्युध्यस्वभारत ययेनं वेत्तिहन्तारञ्यश्चैनं मन्यते हतम् उभौ तौ न विजानीतो हन्ति न हन्यते न जायते म्रियते वा कदाचिन्नायम् भूत्वा भविता वा न भूयः अजो नित्यः शाश्वतोऽयं पुराणो न हन्यते हन्यमाने शरीरे वेदाविनाशिनं नित्यं व्ययेन मजमव्ययं कथं स पुरुषः पार्थकङ्घातयति हन्तिकं वासांसि जीर्णानि यथा विहाय न वानि गृह्णाति नरोपराणि तथा शरीराणि विहाय जीर्णान्यन्यानि संयाति न वानि नैनं छिन्दन्ति शस्त्राणि नैनं दहति पावकः न चैनं क्लेदयन्त्यापो न शोषयति मारुतः अच्छेद्योयमदाह्योऽयमक्लेद्यो शोष्य एव च नित्यः सर्वगतः स्थाणोरचलोऽयं सनातनः अव्यक्तोऽयमचिन्त्योऽयमविकार्योऽयमुच्यते तस्मादेवं विदि त्वैनं नानुशोचितुमर्हसि अथ च नित्यजातं नित्यं वा मन्यसे मृतं तथापि त्वं महाबाहो नैनं शोचितुमर्हसि जातस्य हि ध्रुवो मृत्युर्ध्रुवं मृतस्य च तस्मादपरिहार्येऽर्थेन त्वं शोचितुमर्हसि युवति ओु इ श्लोकलादौ ಮುಂದುವರಿದ ಶ್ಲೋಕಗಳೊಂದಿಗೆ ಮತ್ತೆ ಬರ್ತೇನೆ ಧನ್ಯವಾದಗಳು